பக்த கோடிகள் அனைவருக்கும்ிரமணிய பகுதி ஒன்று பெருமையுடன் அளிப்பதில் முருகனேடைய சீனிவாசன் விஸ்வநாதன் பெருமைப்படுகிறேன் வணக்கம் எல்லோரும் சுப்பிரமணிய சரஸ்வரநாமம் சொல்லி முருகனே அருள் பெறுமாறு வேண்டிக் கொள்கிறேன் வணக்கம் ஓ सिन्दाय सत्रये नमः ॐ अनगाय नमः ॐ आशोभाय नमः गीताय नमः अनादवत्सराय नमः अमोगाय नमः शोगाय नमः अजराय नमः अभयाय नमः त्य उदाराय नमः आगहिराय नमः ओख्याय नमः अत्रिदासदाय नमः ओ आनन्दमहि नमः अपाराय नमः आनन्दसौख्यप्रदाय नमः ओ आनन्दाय नमः ॐयाय नमः आनन्दमोक्षदाय नमः अनदाये नमः वररमेयाय नमः अक्षराय नमः अक्षुदाय नमः अगल्मषिै नमः

अनादनादाय नमः ओम अमलाय नमः ओम अप्रामत्काय नमः अमरप्रभवे नमः अरिन्दमाय नमः अखलाय नमः निमादिगुणरण्याय नमः ो असञ्चलायर्नमः अमरस् दाय नमः अगलङ्गाय नमः ओमितासनाय नमः अ निबुवे नमः ओ अनवत्याङ्गाय नमः ऊत्पुदाय नमः गाय नमः ओदिन्द्रियाय नमः ॐ अमेयात्मने नमः सृञ्चायाय नमः अव्यक्तलक्षणाय नमः ओपद्विनाशागाय नमः